ॐ श्री गणेशाय नमः। अथ ऋणमोचक मङ्गलस्तोत्रम्। मङ्गलो भूमिपुत्रस्य ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकष्टनिरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगपहारकः वृष्टे कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेषं मृणमासु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये हृपमृत्यवः भयक्लेशमनस्तापाः नश्यन्तु मम सर्वदा। अतिवक्रदुराराध्य भोगभुक्तिजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरञ्चे शिवविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मिन् शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयातुरः। एभिर्द्वादशभिः श्लोकैर्यः स्तोति च धरासुतं महती श्रियमाप्नोति मङ्गलो यपरो युवा। लो भूमिपुत्रस्य ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकष्टनिरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगपहारकः वृष्टे कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेषं मृणमासु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये हृपमृत्यवः भयक्लेशमनस्तापाः नश्यन्तु मम सर्वदा। अतिवक्रदुराराध्य भोगभुक्तिजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरञ्चे शिवविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मिन् शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयातुरः। एभिर्द्वादशभिः श्लोकैर्यः स्तोति च धरासुतं महती श्रियमाप्नोति मङ्गलो यपरो युवा। लो भूमिपुत्रस्य ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकष्टनिरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः। अङ्गारको यमश्चैव सर्वरोगपहारकः। वृष्टे कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेषं मृणमासु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये हृपमृत्यवः भयक्लेशमनस्तापाः नश्यन्तु मम सर्वदा। अतिवक्रदुराराध्य भोगभुक्तिजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरञ्चे शिवविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मिन् शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयातुरः। एभिर्द्वादशभिः श्लोकैर्यः स्तोति च धरासुतं महती श्रियमाप्नोति मङ्गलोऽयपरो युवा। लो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकष्टनिरोधकः। लोहितो लोहिताक्षश्च सामगानां कृपाकरः। धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः। अङ्गारको यमश्चैव सर्वरोगपहारकः। वृष्टे कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेषं मृणमासु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये हृपमृत्यवः भयक्लेशमनस्तापाः नश्यन्तु मम सर्वदा। अतिवक्रदुराराध्य भोगभुक्तिजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरञ्चे शिवविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मिन् शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयातुरः। एभिर्द्वादशभिः श्लोकैर्यः स्तोति च धरासुतं महती श्रियमाप्नोति मङ्गलोऽयपरो युवा। लो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकष्टनिरोधकः। लोहितो लोहिताक्षश्च सामगानां कृपाकरः। धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः। अङ्गारको यमश्चैव सर्वरोगपहारकः। वृष्टे कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः। न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेषं मृणमासु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये हृपमृत्यवः भयक्लेशमनस्तापाः नश्यन्तु मम सर्वदा। अतिवक्रदुराराध्य भोगभुक्तिजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरञ्चे शिवविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मिन् शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयातुरः। एभिर्द्वादशभिः श्लोकैर्यः स्तोति च धरासुतं महती श्रियमाप्नोति मङ्गलो यपरो युवा। लो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकष्टनिरोधकः। लोहितो लोहिताक्षश्च सामगानां कृपाकरः। धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः। अङ्गारको यमश्चैव सर्वरोगपहारकः। वृष्टे कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः। न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेषं मृणमासु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये हृपमृत्यवः भयक्लेशमनस्तापाः नश्यन्तु मम सर्वदा। अतिवक्रदुराराध्य भोगभुक्तिजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरञ्चे शिवविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मिन् शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयातुरः। एभिर्द्वादशभिः श्लोकैर्यः स्तोति च धरासुतं महती श्रियमाप्नोति मङ्गलो यपरो युवा। इति श्री ऋणमोचकमङ्गलस्तोत्रम्।